येनाक्षरसमाम्नाय महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनिं नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं चक्रमतोऽस्मि मुनित्रयं श्रोत्रार्हन्ति च नैपुण्यैः महर्षिभिर्हरदिवं तोष्टूयमानो निर्विजयतेतराम्। इदानीं वयं अस्माकं प्रकरणं चलति। किं सूत्रं चलति? किञ्चित् विवरणम् अवशिष्टम् आसीत्। यस्य विभाषा इत्यत्र एकाच्येव दरिद्रतः इति। एतद् वाक्यद्वयम् अहं त्यजामि इदानीं। किञ्चित् विवरणमधिकं भवति, तदनन्तरं पश्यामः। इदानीं क्षम्यतां, तत्र इंटरनेट् समस्या। तर्हि अत्र वयं पश्यामः, शुद्ध स्वान्त ध्वान्त लग्न म्लिष्ट विरिब्ध फाण्ड बाढानि इति एकं पदं प्रथमा बहुवचने। मंध मनस् तमस् सक्त अविस्पष्ट स्वर अनायास भृशेषु इति द्वितीयं पदम्। इति द्विपदं सूत्रं। सप्तमी तत्र बहुवचनम् इति अस्ति। शुद्धश्च स्वान्तं च ध्वान्तं च लग्नं च म्लिष्टं च विरिब्धश्च फाण्डं च बाढं च तेषाम् इतरेतरयोगद्वन्द्वः। शुद्ध स्वान्त ध्वान्त लग्न म्लिष्ट विरिब्ध फाण्ड बाढानि इति प्रथमान्तं शब्दम्। मंथ पुनः द्वितीयमस्ति। मंथश्च मनश्च तमश्च सक्तश्च अविस्पष्टश्च स्वरश्च अनायासश्च भृशश्च इति तेषाम् इतरेतरयोगद्वन्द्वः। मंथ मनस्तमस्सक्त अविस्पष्ट स्वर अनायास भृशाः इति तस्य सप्तमी बहुवचनम्। तत्र एते शब्दाः निपात्यन्ते। के शब्दाः? एते क्त्वान्त शब्दा तान्त तप्रत्यान्त शब्दाः निपात्यन्ते। क्षुब्ध स्वान्त ध्वान्त लग्न म्लिष्ट विरिब्ध फाण्ड बाढ इत्येते निपात्यन्ते यथासंख्यम्। कस्मिन् अर्थे निपात्यन्ते? यथासंख्यं मंध इत्यर्थे क्षुब्ध इति शब्दः, मनः इत्यर्थे स्वान्त इति शब्दः, तम इत्यर्थे ध्वान्तः, पुनः किमस्ति? मन इत्यर्थे ध्वान्तः, पुनः लग्नम् इत्यर्थे
लग्नम् इति तत्र सक्त इत्य तमः ध्वान्त सक्त इत्यर्थे सक्त इत्यर्थे पुनः लग्न इति तदनन्तरं विस्पष्ट इत्यर्थे म्लिष्ट इति एवम् एकैकस्य अर्थेषु अविस्पष्ट स्वर अनायास भृश इत्येतेषु अर्थेषु एते शब्दाः इति एते निपात्यन्ते इति उक्तं तत्र निपातनार्थम् इदं सूत्रं निपातनं क्रियते अत्र तत्र एवमस्ति एकैकं शब्दं वयं पश्यामः तर्हि मन्थमनस्तमस्सक्ता विस्पष्टस्वर अनायास भृशेषु एतेषु अर्थेषु क्षुब्धस्वान्तध्वान्तलग्नम्लिष्टविरिब्धपाण्डपाठानि निपात्यन्ते इति सूत्रार्थः एवं भवति एकैकं पश्यामः सूत्रार्थं पश्यामः प्रथमं कौमुद्यां किमस्ति इति पश्यामः क्षुब्धादीनि अष्टौ अनिट्कानि निपात्यन्ते इति उक्तम् अर्थात् प्रकृति प्रत्यय समुदायः यदि मन्थ मनस् तमस् सक्त अविस्पष्ट स्वर अनायास अनन्तरं भृश एतेषु अर्थेषु गम्यमानेषु क्रमशः क्षुब्ध स्वान्त ध्वान्त लग्न श्लिष्ट विरिब्ध पाण्ड पाठ इति एते अनिट्कानि रूपाणि इट्रहित रूपाणि निपात्यन्ते इति उक्तम् अर्थात् तदेव क्षुब्धादीनि अष्टौ अनिट्कानि इत्युक्ते इट्रहित शब्दाः निपात्यन्ते समुदायेन निपात्यन्ते कस्मिन् केषु वाच्येषु मन्धादिषु अर्थेषु वाच्यं नाम अर्थः मन्धादिषु अर्थेषु एते शब्दाः निपात्यन्ते इति उक्तं तत्र तर्हि तत्र एतेन कथं रूपं भवति कथं तस्य प्रक्रिया भवति इति वयं तद् पश्यामः तद् एकैकं वयं पश्यामः इदानीं तत्र एकमस्ति प्रथममस्ति तत्र किं प्रथमं रूपमस्ति क्षुब्धः इति रूपमस्ति क्षुब्धः तत्र पश्यामः द्रवद्रव्यसम्पृक्ताः सक्तवः मन्थः मन्थशब्दस्य विवरणं करोति प्रथमं मन्थ इत्यर्थे क्षुब्धः इति तर्हि मन्थ इत्यस्य कः अर्थः तरलद्रव्यं द्रवद्रव्यसम्पृक्ताः सक्तवः सत्तु तद् भवन्तः जानन्ति सत्तु इति पिष्टं तद् किं तरलद्रव्येण संस्पृष्टः सत्तु तस्य मन्थ इत्युच्यते यदा पीट् इति वयं यदा जलं स्थापयित्वा अथवा दुग्धं स्थापयित्वा सत्तु यत् स्थापयति तस्य नाम अस्ति मन्थः इति द्रवद्रव्यसम्पृक्ताः सक्तवः मन्थः इत्युच्यते मन्थनदण्डः अपि मन्थः इत्युच्यते मन्थनदण्डः इत्युक्ते वयं जानीमः यदा वयं दधि तस्य आलोडनार्थं यस्य दण्डस्य उपयोगं कुर्मः तस्य मन्थनदण्डः इत्युच्यते मन्थनदण्डो नाम आलोडनस्य यः दण्डः तत्र तदस्ति तर्हि एवं द्रवद्रव्यसम्पृक्ताः सक्तवः मन्थः मन्थनदण्डश्च इति अस्ति तर्हि तदर्थम् उक्त्वा तदनन्तरं पुनः शब्दस्य निष्पत्तिं दर्शयति क्षुब्धः मन्थश्चेत् इति क्षुब्धः मन्थश्चेत् मन्थ अर्थः भवति चेत् क्षुब्धः इति भवति क्षुभसञ्चलने इति धातु शुभसञ्चलने इति धातुतः अयं शब्दः निष्पन्नः भवति शुभसञ्चलने इति धातुः अस्ति तत्र एकक्षणं शुभ संचलने इति शुभ इति भुवादिगणे अस्ति धातु क्षोभते इत्यर्थे इति रूपं भवति क्षोभते क्षोभेते क्षोभन्ते क्षोभसे क्षोभेते क्षोभध्वे क्षोभे क्षोभावहे क्षोभामहे इति तत्र क्षुभ धातु
शुभ धातोः शुभ संचलने इति धातु टू बी एजिटेटेड टू शेक टू डिस्टर्ब टू ट्रेम्बल टू बी एंग्री इत्यादि भिन्न भिन्न अर्थेषु एतस्य प्रयोगः भवति तर्हि एतेन सूत्रेण किं भवति वृषेषु इति सूत्रेण तत्र इट् न भवति इट् रहितं भवति इट्टभावः भवति इट्टभावः भूत्वा शुभ तत्र पश्यामः शुभ इति भवति शुभ इति धातु भवति तस्मात् तप् प्रत्ययः भवति इट् न भवति इति वैशिष्ट्यम् इट् निपा इट् वस्तुतः भवितुमर्हति परन्तु इट् रहितशब्दः अत्र निपात्यते क्षुभता इति भवति क्षुभता इति स्थिते इट् रहितमस्ति इति तत्र एतत् झषस्तधोर्धोर्धः इति सूत्रेण तत्र धकारः आदेशः भवति तत्र धकारः आदेशः भवति चेत् किं भवति क्षु इति भवति आदेशद्वयं भवति एकं तु तकारस्य स्थाने धकारादेशः भवति भकारस्य स्थाने जस्त्वं भवति भकारस्य स्थाने जस्त्वं भवति चेत् भ इति भवति तदनन्तरम् अत्र धकारः भवति मिलित्वा क्षुब्ध इति शब्दः भवति क्षुब्ध इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययरुत्वे विसर्गे क्षुब्धः इति रूपं भवति इति अत्र इट् इट् रहितत्वम् अथवा इट्टभावः वस्तुतः निपात्यते इति एकः विषयः तदनन्तरम् एकैकं शब्दं वयं किञ्चित् वेगेनैव दृष्ट्वा अग्रे गच्छामः अग्रिममस्ति अग्रिमं तत्र उक्तमस्ति तत्र किमस्ति स्वान्तं मनः स्वान्तम् इत्युक्ते मनः इत्यर्थे स्वान्तम् इति शब्दः निपात्यते मनः इत्यर्थे स्वान्तम् इति शब्दस्य एतत् करोति स्वनशब्दे इति धातु स्वनशब्दे इति धातु अस्ति स्वन इति शब्दः स्वनशब्दे इति भुवादिगणधातुः तत्र कस्मिन् अर्थे भवति टु सौण्ड् इति स्वन तत्र परस्मैपदी अस्ति स्वनति स्वनति स्वनतः स्वनन्ति स्वनः इति वीणायाः स्वनः इति शब्दः इत्यर्थे स्वनसि स्वनतः स्वनता इति भवति तर्हि तत्र स्वन् धातु भवति स्वन् धातोः तप्रत्ययः भवति तत्रापि एवमेवं भवति इट्टभावः भवति तत्र तप्रत्ययः तदनन्तरं प्राप्तस्य इट् निषेधः भवति चेत् तत्र स्वनता इति वदति तत्र उपधायाः दीर्घः भवति एकं सूत्रं वयम् इतः पूर्वं पठितवन्तः अनुनासिकस्य क्विचलोः किङिति इति सूत्रम् अनुनासिकस्य क्विचलोः किङिति वयम् इतः पूर्वं पठितवन्तः तं सूत्रं वयं पठितवन्तः भवन्तः स्मरन्ति अन्यथा पुनः भवन्तः द्रष्टुं शक्नुवन्ति अनुनासिकस्य क्विझलोः किङिति इति सूत्रेण तत्र उपधायाः तत्र किं भवति उपधायाः दीर्घः भवति उपधायाः दीर्घः भवति चेत् तत्र उपधा दीर्घे सति स्वा न इति भवति स्वानत इति भवति स्वानत इति स्थिते सति तत्र नकारस्य अनुस्वारस्य पुनः परसवर्णे सति स्वान्त इति शब्दः निष्पद्यते स्वान्त इति प्रातिपदिकं भवति स्वान्त इति प्रातिपदिकं भवति चेत् तस्मात् नपुंसकलिङ्गे सुप्रत्यये अमादेशे पूर्वरूपे स्वान्तम् इति रूपं भवति सुप्रत्ययः अनन्तरम् अमादेशः पूर्वरूपं स्वान्तम् स्वान्तम् इत्युक्ते कः अर्थः मनः मनः इत्यर्थः स्वान्तं मनः इति अस्ति तर्हि एवं द्वितीयः शब्दः निष्पन्नः तृतीयः शब्दः अस्ति ध्वान्तं ध्वान्तं तमः इत्यर्थे तमस् इत्यर्थे ध्वान्तम् इति प्रसिद्धः शब्दः तत्रापि एते सर्वे निपात्यन्ते एते शब्दाः वस्तुतः मूलधातुना सह तेषां
बहु अर्थे एवं सम्बन्धः नास्ति। पश्यतु अत्र ध्वनपि एवमेव अस्ति। ध्वन ध्वन धातु भवति। ध्वन धातु भवति चेत् ध्वन शब्दे इति अस्ति। भुवादिगणे ध्वन शब्दे इति अस्ति। तत्र ध्वनति इति शब्दः, ध्वनति इति अस्ति, ध्वन शब्दे इति अस्ति। तत्र वस्तुतः एतस्मिन्नेव गणे द्विवारमस्ति ध्वन इति धातु। 1962 मध्येपि एष एव धातुः अस्ति। तत्र भिन्नः गणः अस्ति तस्य। तत्र एवमस्ति ध्वन धातु। ध्वन धातु कस्मिन् अर्थे? अस्मिन्नेव अर्थे अस्ति, शब्दे। यदा स्वन धातु इव ध्वन धातु अपि शब्दे इति अस्ति, सौण्ड् इत्यर्थे अस्ति, टु सौण्ड्। तर्हि तस्मादपि एवमेवं तत्र तप्रत्ययः, तदनन्तरम् इट् अभावः भवति चेत् तत्र किं भवति? ध्वा न इति भवति। तस्मात् तप्रत्ययः ध्वनत इति भवति। ध्वनत इति स्थिते तत्र एतेनैव सूत्रेण अनुनासिकस्य क्विचलोः किङ् इति सूत्रेण उभधा दीर्घः भवति। उभधा दीर्घः भवति चेत् तत्र ध्वा इति भवति, ध्वान त इति भवति। अनन्तरं यथा पूर्वम् अनुस्वारस्य परसवर्णो भूत्वा ध्वान्त इति भवति। ध्वान्तम् इति भवति। नपुंसकलिङ्गे नपुंसकलिङ्गे तत्र किं भवति? नपुंसकलिङ्गं तत्र सुप्रत्यय अमादेशे पूर्वरूपे ध्वान्तम् इति। ध्वान्तं तमः इति उक्तं। ध्वान्तम् इत्युक्ते तमः, अन्धकारः इत्यर्थः। ध्वान्तं तमः इत्यर्थः। तदनन्तरं पुनः अग्रे वयं गच्छामः। तत्र अग्रिमम् उदाहरणमस्ति। अग्रिमशब्दः अस्ति लग्नं। लग्नम् इति तप्रत्ययान्तः शब्दः। लग्नम् इति, लग्नं सक्तः। लग्नं नाम सक्तं। निष्ठानत्वमपि निपातनात् इति अस्ति। तत्र तकारस्य, निष्ठातकारस्य नकारादेशः भवति, सोऽपि निपातनादेव भवति इति अस्ति। अर्थात् जुड्ना इत्यादिषु अर्थेषु सक्तम् इत्यर्थे लग्नः। मनः लग्नम् इत्यादिकं वयं वदामः खलु। यदा तेन कारणेन अहं पश्यामि मराठी भाषायाम् एवं विवाहस्यापि लग्नम् इत्यपि वदन्ति। अहं पश्यामि तदेतेन कारणेन भवति। लग्नम् इति शब्दः मराठी भाषायां विवाहः इत्यर्थे लग्नम् इति वदति। तर्हि तस्यापि आशयः एषः एव अस्ति, जुड्ना अस्ति। तेन अहं पश्यामि अयं शब्दः अपि संस्कृतशब्दः स्यात्। तर्हि कथं लग्नम् इति शब्दः निष्पन्नः इति पश्यामः। लग्नम् इति शब्दः तत्र पश्यतु, तत्र कः धातुः भवति? एतत् लगे संगे इति धातुः, नवीनधातुः। लगे संगे इति धातुः अस्ति। पश्यामः, लगे संगे इति भुवादि धातुः अस्ति। पश्यतु, यदा तस्य रूपं पश्यतु, लगति। एतद् हिंदी भाषायामपि एतस्य प्रयोगः बहु अधिकः लगता है। यदा तु तत्र अस्ति लगति लगतः लगन्ति, लगसि लगतः लगथा, लगामि लगावः लगामः इति सिद्धरूपं भवति। लगधातु संगे संगार्थे भवति। तर्हि लगधातोः इदानीं पश्यामः कथं रूपसिद्धिः भवति लग्नम् इति शब्दस्य। तत्र लगधातोः तप्रत्ययस्य ककारलोपे तत्र लगत इति स्थिते इट्टागमः न भवति। निषेधः निपातितः अनेन सूत्रेण। इट्टभावः प्लस् इदानीं किं भवति? तकारस्य
तकारस्य नकारादेशः अपि निपातितः, अनेन सूत्रेण निपातितः। तेन किं भवति? लग्न इति भवति। लग्न इति शब्दः भवति। लग्नशब्दात् पुनः सुप्रत्ययः भवति। सुप्रत्ययस्य अमादेशः भवति। तत्र लग्नम्, तर्हि तत्र एवं भवति। लग्नम् इति शब्दः कस्मिन् अर्थे? सक्तम् इत्यर्थे। लग्नं नाम सक्तम् इत्यर्थः। लग्नं सक्तम् इत्यर्थे तथा प्रयोगः भवति। लग्नं सक्तम् इति प्रयोगः भवति। रैट्? सः शब्दः तत्र निपातनद्वयम्। इट् अभावः अपि निपात्यते, तेन सह एतदपि निपात्यते। किं निपात्यते? तत्र नक्तकारस्य निष्ठातकारस्य नकारादेशः अपि निपात्यते। एवं तत्र विवरणम्। तदनन्तरं पुनः किमस्ति? अग्रिमं म्लिष्टम् अविस्पष्टम् इति। अविस्पष्टं, यदा स्पष्टता नास्ति, अविस्पष्टम् इत्यर्थे कः शब्दः निष्पद्यते? म्लिष्टम् इति शब्दः। म्लिष्टम् इति शब्दः तत्र निष्पद्यते। म्लेच्छ अव्यक्तायां वाचि इति धातुः अस्ति। म्लेच्छ धातु। म्लेच्छ धातु अव्यक्ते शब्दे पश्यतु। अयमपि म्लेच्छति इति प्रयोगः। म्लेच्छति, म्लेच्छ अव्यय। अस्मिन् धातौ औपदेशिकावस्थायां केवलं चकारः विद्यते, न हि चकारः। तत्र पश्यतु, धातोः वैशिष्ट्यं पश्यतु। औपदेशिकावस्थायाम् इत्युक्ते यदा धातुपाठे अत्र मध्ये चकारः नास्ति, म्लेच्छ इति अस्ति, परन्तु प्रक्रियायां नित्यं दीर्घादित्यनेन सूत्रेण तत्र किं भवति? तुक् आगमः भवति। तस्माद् अग्रे स्तोः स्तुनाश्चुः इत्यनेन स्तुत्वे कृते चकारः जायते। अतः अन्तिमरूपेषु नित्यं च इत्येव श्रूयते। अतः अत्रापि अन्वेषणसौकर्यार्थं चकारसहितः धातुः एव निर्दिष्टः अस्ति। प्रक्रियायां भवति अयं चकारः। वस्तुतः धातौ चकारः नास्ति, धातौ केवलं चकारः एव। तर्हि तत्र दीर्घादिसूत्रेण तत्र तुक् आगमः भवति मध्ये। म्ले त छ इति भवति। म्ले त छ स्तोश्चुनाश्चुः इति सूत्रेण स्तुत्वं भवति, म्लेच्छ इति भवति। परन्तु वयं यदा अस्माकं प्रक्रियानिमित्तं तु वयं तत्र एवमेव म्लेच्छ इत्येव पश्यामः। तर्हि म्लेच्छ धातु कस्मिन् अर्थे? टु स्पीक् इन्डिस्टिङ्क्ट्लि, टु मर्मर्, टु ब्लाबर् इत्यादिषु अर्थेषु म्लेच्छ इति शब्दः भवति। सः म्लेच्छति। म्लेच्छति यदि कोऽपि, यदा वयं गृहे वा कुत्रचित् कलहं कुर्मः, तर्हि एकः चित्वा किञ्चित् किमपि करोति, तर्हि वयं वदामः खलु मर्मरिङ्ग् इति वयं वदामः तस्य। तदर्थं म्लेच्छति इति शब्दः भवति। म्लेच्छति, सः किमपि म्लेच्छति इति वदति चेत् सः किमपि मर्मर् करोति इति अर्थः तस्य, इति आशयः। एषः किञ्चित् इदानीं पर्यन्तम् आगतः धातुः नास्ति इति कृत्वा किञ्चित् अधिकविवरणं कृतवान्। तत्र म्लेच्छ इति भवति धातु। म्लेच्छ धातोः तप्रत्ययः भवति, म्लेच्छ इति भवति। म्लेच्छ धातु अस्ति खलु, म्लेच्छ धातु, तस्मात् तप्रत्ययः म्लेच्छत इति तिष्ठति। तत्र अत्रापि सर्वं समानं यथा पूर्वं। म्लेच्छ तत्र धातुपरिचयार्थम् एक्चुअली एतानि विवरणानि कुर्वन् अस्मि। धातवः नवीनाः धातवः, तेषाम् अध्ययनं करणीयं। तत्र निपातनेन किं भवति? निपातनेन अत्र निपातविषयद्वयम्। इदानीम् इडाभावः निपातितः, इडभावः निपातितः। तदनन्तरं पुनः किमस्ति? निपातनेनैव एकारस्य स्थाने तत्र इकारः भवति। म्लेच्छ इत्यस्य एकारस्य स्थाने तत्र किं भवति? इकारः भवति। इकारः भवति चेत्
तत्र किं भवति म्लिच्छ इति भवति म्लिच्छ इति रूपं भवति म्लिच्छ म्लिच्छता इति भवति म्लिच्छता इति भवति चेत् तत्र पुनः किं भवति म्लिच्छता इति स्थिते चकारसहित चकारस्य व्रश्च भ्रश्च इति सूत्रं वयं जानीमः तेन सूत्रेण शशौ इति सूत्रेण षकारादेशः भवति छकारस्य षकारादेशः भवति तर्हि किं भवति द्वयोः मिलित्वा भवति चकारसहित चकारस्य किं भवति षकारादेशः भवति षकारादेशः भवति चेत् म्लिश अरे दीर्घः भवति अत्र म्लि इति ह्रस्वः अपेक्षितः न म्लि इति भवति तदनन्तरं तत्र तस्य स्थाने षकारः भवति एतयोः द्वयोः स्थाने चकारयोः स्थाने षकारः भवति षकारः भवति चेत् व्रश्च भ्रश्च इति सूत्रेण षकारः भवति तर्हि एवं भवति म्लिष्यता इति भवति ष्टुनाष्टुः इति सूत्रेण तकारस्य स्थाने टकारादेशः भवति तर्हि म्लि इति भवति अनन्तरं ष भवति अनन्तरं तत्र टकारः भवति मिलित्वा म्लिष्ट इति रूपं भवति म्लिष्ट इति भवति नपुंसकलिङ्गं रूपं म्लिष्टम् अविस्पष्टं सुप्रत्ययः अमादेशः पूर्वरूपं तर्हि म्लिष्टं कस्मिन् अर्थे अविस्पष्टम् इत्यर्थे अविस्पष्टम् इत्यर्थे किं भवति म्लिष्टम् अविस्पष्टम् इति यत्र स्पष्टता नास्ति तादृशप्रयोगः भवति तत्र म्लिष्टम् इति शब्दः प्रयुज्यते इति तत्र म्लेच्छ धातुतः तप्रत्ययान्तः शब्दः अस्ति म्लिष्टम् इति शब्दः तदनन्तरं पुनः विरिब्धः स्वरः विरिब्धः इति शब्दस्य तत्र किं भवति स्वर इत्यर्थे विरिब्धः इति शब्दस्य निपातनं क्रियते मूलधातु अस्ति रेभृ धातु वि उपसर्गः अस्ति अत्र वि उपसर्गः अस्ति मूलतः धातु अस्ति रेभृ रेभृ शब्दे इति धातु पश्यतु रेभृ शब्दे इति धातु रेभते रेभते रेभेते रेभन्ते रेभसे रेभेते रेभध्वे रेभे रेभावहे रेभामहे इति सिद्धरूपमस्ति तस्य रेभृ धातु अवशिष्यते रेभ इति अवशिष्यते रेभ इति अवशिष्यते रेभृ धातु मूलतः रेभ धातु वि उपसर्गः किं भवति धातु अस्ति रेभृ इति धातु तत्र रेभ धातु रेभ धातोः तप्रत्ययः रेभ धातोः तप्रत्ययः तत्रापि पुनः तत्र एवमस्ति वि इति वि इति उपसर्गः तर्हि वि रेभ त इति भवति वि इति उपसर्गपूर्वक तत्र विरेभ वि इट्टभावः निपात्यते तदनन्तरं तत्र वि रेभ इति भवति तत्र अत्रापि रेभ इत्यस्य एकारस्य निपातनं भवति इकारस्य निपातनं भवति इकारः निपात्यते तर्हि वि रि अनन्तरं भ इति भवति विरिभ त इति भवति विरिभ त विरिभ त इति स्थिते तद्भवन्तः इदानीं जानन्ति चषस्ततोर्धोर्धः इति सूत्रेण तकारस्य स्थाने धकारादेशः भवति फकारस्य स्थाने जस्त्वे बकारादेशः भवति
तर्हि वीरि ब इति भवति। वीरिब इदानीं भकारस्य जस्त्वे भकारे अनन्तरं तकारस्य स्थाने धकारः, तर्हि किं रूपं भवति? विरिब्ध। अत्र किं किं निपात्यते? अत्र निपातनमस्ति, इडभावः निपात्यते, रेभ इत्यस्य एकारस्य स्थाने इकारः निपात्यते, एवं विरिभत। झषस्तदोर्धोर्धः इति सूत्रेण तकारस्य धकारादेशः, भकारस्य जस्त्वे भकारः इति विरिब्धः। सुप्रत्यये रुते विसर्गे विरिब्धः। विरिब्धः नाम किमस्ति? विरिब्धः नाम स्वरः। विरिब्धः नाम स्वरः इत्यर्थः। स्वरः इत्यर्थः इति तदभूत्। तदनन्तरं म्लेच्छ रेभृ अनयोः उभधायाः इत्थमपि निपात्यते। तदभवत्। इदानीं विषयः जातः, अस्माभिः तत्र चर्चा कृता, एतस्य चर्चा कृता। अहम् उक्तवान् तत्र निपात्यते इति। म्लेच्छ इत्यस्य म्लिच्छ, अनन्तरं रेभ इत्यस्य किं भवति? रेभृ इति अनयोः उपधायाः इत्थमपि निपात्यते इति उक्तम्। तत्र एतत् फाण्डम् इत्युक्ते अनायाससाध्यः कषायविशेषः। माधवस्तु नवनीतभावात् प्रागवस्थापन्नं द्रव्यं फाण्डमिति वेदभाष्ये आह इति। तत्र भाण्डविषये, फाण्डम् इति शब्दस्य विषये किञ्चित् विवरणम् अस्ति। तत्र फाण्डमिति वेदेषु कः अर्थः? यदा वयं दधि मथनं कुर्मः, तर्हि दधि मथनकाले नवनीत उत्पत्तेः पूर्वं, मथनस्य आरम्भे नवनीत उत्पत्तेः पूर्वं च मध्ये या अवस्था अस्ति तस्य भाण्डम् इति शब्दः। तस्य कृते भाण्डम् इति शब्दः। अर्थात् नवनीतं न भवति, आरम्भकालः। तन्मध्ये यदा नवनीत उत्पत्तेः पूर्वतनावस्था भाण्डम् इत्युच्यते। माधवो नाम आचार्यः, माधवीय धातुवृत्ति, तस्य मतम् एवमस्ति। नवनीतभावात् प्रागवस्थापन्नं द्रव्यं, नवनीत उत्पत्तेः पूर्वं यद् द्रव्यम् उत्पन्नं भवति तद् भाण्डम् इति वेदभाष्ये आह। परन्तु सामान्यार्थः किमस्ति? अनायाससाध्यम् इत्यर्थे भाण्डम् इति प्रयोगः। अनायाससाध्यं कषायविशेषः इति, कश्चन कषायविशेषः इत्यर्थे अनायाससाध्यं कषायविशेषः इति तत्र विवरणम् अस्ति। यदश्रुतमपिष्टं च कषायमुदकसंसर्गमात्राद् विभक्तरसभीषदुष्णं तत्पाठम् इत्युच्यते इति वृत्तौ स्थितं, माधवीयवृत्तौ। तत्र एवम् अनायासकृतभाण्डम् इति अमरः, अमरकोशे तु एवमस्ति। अस्तु नाम एवं तस्य विवरणमस्ति, अनायाससाध्यम् इति। धातुः अस्ति, पश्यामः वयं रूपं कथं भवति इति पश्यामः। धातुः अस्ति फण, फण धातु, फणगतौ इति धातुः अस्ति। फणगतौ इति धातु। तत्र परस्मैपदी भुवादि फणति, फणति भणतः भणन्ति, एतेषां प्रयोगाः कुत्र भवन्ति इति न दृश्यते। फण इति धातु गतौ, गत्यर्थे, गच्छति इत्यर्थे, टू गो, टू टेक अवे, चाम इत्यादिषु अर्थे फणति भणतः भणन्ति, फणसि भणतः भणता, फणामि फणावः फणामः इति सिद्धरूपमस्ति। फणधातोः अयं शब्दः निष्पन्नः भवति। तत्र फणधातु, फणधातोः तप्रत्ययः। अत्र किं किं भवति इति पश्यामः। फणधातोः तप्रत्ययः इडागमः, तद् यथा पूर्वम् इडागमस्य निषेधः। अत्र इडागमः तु न भवति। इडागमः
इडागमस्य प्रतिषेधः अस्ति अनेन सूत्रेण। तदनन्तरं पुनः किं भवति अनुनासिकस्य क्विछलोः किङिति सूत्रेण उपधायाः दीर्घः भवति चेत् फा इति भवति। न इति भवति फा फाण इति अस्ति। फाण त इति भवति दीर्घः जातः। किं सूत्रं तत्र अनुनासिकस्य क्विछलोः किङिति इति सूत्रेण दीर्घः। नकारस्य परवर्ती तकारस्य ष्टुत्वं, तकारस्य परवर्ती तकारः तस्य ष्टुत्वं भवति। ष्टुत्वं भवति चेत् किं भवति फा फा इति भवति। ष्टुत्वं भवति चेत् अनन्तरं न भवति। अनन्तरं तत्र टकारः भवति, टकारः भवति। एवं भवति फाण्ट इति भवति। ष्टुनाष्टु फाण्ट इति भवति। तस्मात् सुप्रत्ययः सुप्रत्यये सति तत्र अमादेशे पूर्वरूपे तत्र किं भवति फाण्टम् इति भवति। मुद्रणे किञ्चित् समयः भवति। फाण्टम् इति भवति। फाण्टम् इति भवति। फाण्टम् इत्युक्ते कः अर्थः अनायाससाध्यः इति। अनायाससाध्यः अनायाससाध्यः इत्यर्थे फाण्टम् इति शब्दः भवति। तावदेव तत्र विवरणं करणीयमस्ति। तदनन्तरं पुनः अग्रे गच्छामः। फाण्टम् अनन्तरं बाढं। बाढं भृशम् इति अस्ति। बाढं भृशं भृशधातु भृशधातु तत्र भृशम् इत्यर्थे भृशधातु न भृशम् इत्यर्थे बाढम् इति शब्दः। धातुः अस्ति बाहृ धातु। बाहृ इति धातुः अस्ति। बाहृ पश्यतु बाहृ प्रयत्ने इति धातु। बाहृ प्रयत्ने बाहते बाहृ इति धातुः अस्ति परन्तु अनुबन्धलोपे बाह इति भवति। बाहते बाहेते बाहन्ते बाहसे बाहते बाध्वे बाहे बाहावहे बाहामहे इति सिद्धरूपं तत्र प्रयत्नार्थे बाहते यदा प्रयत्नं करोति इत्यर्थे अहं बाहे इति अहं कृदन्तप्रकरणाय बाहे इत्युक्ते अहं कृदन्तप्रकरणं पठितुं प्रयत्नं कुर्वन्नस्मि इति तस्य आशयः। एतादृशशब्दानां प्रयोगः करणीयः। यदि अन्यथा किं भवति एते सर्वे शब्दाः नष्टाः भवन्ति अग्रे गत्वा। एतस्य प्रयोगः एव न भवति अग्रे। तस्मात् यदा मम अत्र एव उपविष्टेषु यदि शिक्षकाः सर्वे सन्ति भवन्तः अथवा छात्राः ते भवन्तः एतद् बुद्ध्या एतादृशशब्दानां प्रयोगं कुर्वन्ति। प्रथमवारं वदति कोऽपि न अवगच्छति। विवरणं करणीयं भवति आरम्भे। मन्दं मन्दं प्रचारः भवति। कः शब्दः बाह इति धातु। बाह इति धातु भवति। बाह इति धातोः तप्रत्ययः बाहता। बाहता इति इडागमाभावः प्रथमः निपातः निपातनं प्रथमं निपातनं। तदनन्तरं बाहता इति स्थिते होठः इति सूत्रं वयं जानीमः। होठः इति सूत्रेण किं भवति अकारस्य स्थाने ढकारादेशः भवति। ढकारादेशः भवति। तर्हि बाठ इति भवति। बाठ इति भवति। तस्मात् तप्रत्ययः बाठता इति भवति। बाठता इति भवति चेत् तत्र निष्ठातकारस्य किं भवति निष्ठातकारस्य इदानीं झषस्तदोर्धोर्तता इति सूत्रेण थकारादेशः भवति। तदनन्तरं तस्य
किं किं भो अत्र दीर्घ अस्ति किञ्चित् प्रक्रिया बा बाठ इति अभवत् बाठ इति अस्ति चषस्तदूर्दूर्धः इति सूत्रेण किं भवति अत्र तकारस्य स्थाने थकारादेशः बाठ ध इति भवति नेक्स्ट किं भवति ष्टुनाष्टुः ष्टुनाष्टुः इति सूत्रेण तत्र किं भवति थकारस्य पुनः ठकारादेशः भवति तत्र बा ढ इति भवति बाठ अनन्तरं ठ इति भवति राइट बाढ ठ ठो ठे लोपः इति सूत्रेण पूर्वठकारस्य लोपः भवति पूर्वठकारस्य लोपः भवति चेत् किं भवति सत्यम् अभवत् इदानीम् अभवत् खलु बा अनन्तरं झ इति भवति बाठ इति भवति तत्र इदानीं किं भवति तत्र बाठ इति भवति बाठ इति कृते तत्र किं तत्र पुनः सुप्रत्यये अमादेशे पूर्वरूपे बाठम् इति तत्र रूपं भवति तत्र मम पुस्तके किञ्चित् अधिकं विवरणं किमपि दृश्यते परन्तु तत् संयुक्तिकं न दृश्यते बाठम् इति अस्तु बाहुर्प्रयत्नेक्तः इडभावः ठत्वदत्तष्टुत्व ठलोपः राइट राइट ठलोपः एतदेव पश्यन् आसं बाहुर्मनोरमायां किमस्ति इति इडभावः ठत्वं धत्वं ष्टुत्वं तदनन्तरं पुनः किं किमस्ति ठलोपः इति एतावदुक्त्वा अयं विषयः अत्र समाप्तः अन्यत्र तु इति तत्र उच्यते अन्यत्र तु बाठम् इति पृष्ठम् अन्यत्र तु अर्थात् भिन्नेषु यदा इदानीम् एतेभ्यः धातुभ्यः एतेषु अर्थेषु क्षुब्ध स्वान्त इत्यादि शब्दाः निपातिताः अन्येषु अर्थेषु यदा क्षुभधातोः मन्थ इत्यर्थः नास्ति चेत् अन्येषु अर्थेषु रूपं भिन्नं भवति तत् कथं भवति पश्यतु क्षुभितम् इत्यादि रूपं भवति क्षुभितं स्वनितं ध्वनितं लघितं म्लेच्छितं विरेभितं फणितं बाहितम् इत्यादि रूपाणि भवन्ति अन्यत्र क्षुद्धो राजा इति तु आगमशास्त्रस्य अनित्यत्वात् इति अस्ति तत्र कश्चन प्रयोगः तर्हि कथं राजा क्षुब्धः तत्र मन्थार्थः नास्ति क्षुब्धो राजा इत्यत्र मन्थार्थः नास्ति तर्हि कथं तत्र निपातनम् अभवत् इति प्रश्नः क्षुब्धः राजा तत्र मन्थः इत्यर्थः नास्ति तथापि क्षुब्धः इति निपातितः शब्दः दृश्यते तर्हि तत्र एवमस्ति तत्र पृच्छति एवं भवति तर्हि समाधानमस्ति आगमशास्त्रम् अनित्यम् इति परिभाषा आगमशास्त्रम् अनित्यमस्ति आगमशास्त्रम् इति आगमविधिः यत्र अनित्यता भवति तस्मात् किं भवति तत्र आगमशास्त्रम् अनित्यम् इति कृत्वा तत्र न भवति इति क्षुब्धः इति रूपं भवति इति तत्र इट् न आगतमस्ति तेन क्षुब्धः इति प्रयोगः आगतः इति अस्ति तत्र आगमशास्त्रस्य अनित्यत्वम् आश्रित्य परिभाषाविषयः परिभाषा अस्ति आगमशास्त्रम् अनित्यम् इति परिभाषा अस्ति परिभाषा आधारेण सः शब्दः निष्पन्नः इति एतस्मिन् विषये अधिकं विवरणं यदा परिभाषेन्दुशेखरादि ग्रन्थानाम् अध्ययनेन भवति इदानीं तावदेव अत्र विवरणं करिष्यामि अग्रिमं सूत्रमस्ति तत्र
दृशि शसी वैयात्ये इति सूत्रम्। दृशि शसी वैयात्ये। तत्र शब्दद्वयं पदद्वयं दृशि शसी इति अनन्तरं वैयात्ये इति शब्दद्वयं। दृशिश्च दृशिश्च शसिश्च दृशि शसी इतरेतर योगद्वन्द्वः। दृशि शसी इति दृशिश्च शसीश्च शसिश्च दृशि शसी प्रथमा द्विवचनं। वियातः वियातः इति अविनीतः इत्यर्थः। वियातः इत्युक्ते अविनीतः अविनीतः इत्यर्थे वियातः इति शब्दः। वैयात्ये इत्युक्ते तस्य भावः। वियातः अवनीतः अविनीतः तस्य भावः वैयात्यं तस्मिन् वैयात्ये वैयात्ये अर्थे अर्थात् अविनये अर्थे इत्यर्थः। अविनये अर्थे अथवा अविनीतः इत्यर्थे निष्ठा प्रत्यये परे अविनीत इत्यर्थे वर्तमानात् दृश धातोः शस धातोः च अनिट् भवति इति। अनिट् भवति इट अभावः विधीयते अनेन सूत्रेण। केभ्यः धातुभ्यः दृश धातु शस धातु एतेभ्यः कस्मिन् अर्थे वैयात्ये अर्थे। वैयात्ये अर्थे इत्युक्ते अविनीतत्वे अर्थे। अविनीतत्वम् यत्र अर्थः भवति अविनीतता इति यत्र अर्थः भवति भवन्तः शब्दं जानन्ति। दृष्टः इति वदति। दृष्टः दृष्टः इत्युक्ते अविनीतः इत्यर्थः। सः दृष्टः अस्ति इत्युक्ते सः विनयशीलः नास्ति अविनीतः अस्ति इत्यर्थः। अविनीतः अस्ति इत्यर्थः। दृष्टः विशस्तः विशस्तः इत्यपि अस्ति। विशस्तः तत्र शब्दद्वयमस्ति उदाहरणं। तत्र मनोरमायां सिद्धान्तकौमुद्यां पश्यतु। एतौ निष्ठायाम् अविनये एव अनिटौ स्तः अन्यत्र नास्ति। अन्यत्र यदा पश्यतु अत्र दृष्टः इति विशस्तः इति अन्यत्र दर्शितः विशसितः इति इडभावः भवति। इडभावः भवति। एतस्मिन् अर्थे इड न भवति। अन्यत्र दर्शितः विशसितः इति रूपं भवति। अस्तु तत्र पश्यामः धातुः किमस्ति। दृश धातु पश्यामः। दृश इति धातु भवति। दृश धातोः दृश कस्मिन् अर्थे दृशा प्रागल्भ्ये इति आदित् धातुः अस्ति। दृशा प्रागल्भ्ये इति आदित् धातुः अस्ति। एतदस्ति निदृशा इति अस्ति मूलधातु। निदृशा प्रागल्भ्ये आदित् धातुः अस्ति। तर्हि तत्र एवमस्ति। दृश धातु दृष्णोति स्वादिगणे अस्ति। दृष्णोति दृष्णुतः दृष्णुवन्ति तृष्णोषि तृष्णुतः तृष्णुत तृष्णोमि तृष्णुवः तृष्णुमः इति तत्र एवं धातुः अस्ति। मूलतः धातुः अस्ति दृश धातु। दृश धातोः तत्र किं रूपं भवति पुनः पश्यामः। दृश धातोः तप्रत्ययः भवति। तप्रत्ययः दृश धातोः वैयात्ये अर्थे दृश धातु आदितश्च इति तत्र इट् निषेधः अस्ति एव।
वस्तुतः शसुहिंसायाम् इत्यत्र त्वाप्रत्ययः भवति, तस्यापि उदितो वा इति सूत्रेण इट् विकल्पेन भवति। उभयत्रापि एवमस्ति। आदितश्च इति सूत्रेण तत्र इट् निषेधः अस्ति। अनन्तरं शसुहिंसायाम् इत्यत्र वैकल्पिकमस्ति, यस्य विभाषा इति इष्ट निषेधः भवति। तर्हि तत्र एवमस्ति, इट् निषेधः तु अत्र भवत्येव भिन्नं प्रकारेण, परन्तु अत्र किं भवति, पुनः इट् निषेधः क्रियते, तेन सूत्रेण एतस्य सूत्रस्य स्वभावः नियमस्वभावः, नियमार्थम् इदं सूत्रं, नियमसूत्रमस्ति, नियमार्थम् इदं सूत्रं, नियमसूत्रं भवति। किमर्थम्, अत्र पूर्वमेव इट् निषेधः तु आगतः अस्ति, पूर्वमेव इट् निषेधः अस्ति एव, प्रतिषेधः सिद्ध एव। तर्हि नियमः कः नियमः क्रियते, नियमः एवं क्रियते, किमस्ति, नियमार्थमिति सूत्रेण अविनये एव अनिटौ स्तः, अन्यत्र इट् भवति इति सिद्धान्तकौमुदीकारस्य मतं। पश्यतु, अत्र सूत्रार्थं पश्यतु, एतौ निष्ठायाम् अविनये एव अनिटौ स्तः इति मनोरमाकारः कौमुदीकारः नियमार्थम् इदं सूत्रम् इति स्वीक्रियते, नियमार्थं स्वीकरोति। अत्र एतौ निष्ठायाम् अविनये एव, अन्यथा पश्यतु न, अन्यथा आदिधातुः अस्ति, आदिधातुः अस्ति चेत् आदिदश्च इति सूत्रेण तत्र इट् निषेधः तु पूर्वमेव अस्ति। शसुधातुः अस्ति, शसुधातु उदित् अस्ति, उदित् अस्ति इति कृत्वा उदितो वा इति इट् विकल्पः भवति। इट् विकल्पः भवति चेत् यस्य विभाषा इति सूत्रेण इट् निषेधः भवति। तर्हि उभयत्रापि इट् निषेधः तु अस्ति एव। इट् निषेधः अस्ति चेत् पुनः अनेन सूत्रेण किमर्थम् इट् निषेधः क्रियते, पूर्वमेव सिद्धमस्ति। सिद्धे सत्य आरम्भः नियमः, सिद्धे सत्य आरम्भः नियमः क्रियते, सत्यं खलु। तर्हि अत्र सिद्धान्तकौमुदीकारस्य मतं किमस्ति, सिद्धान्तकौमुदीकारः कथयति अत्र अविनये एव अनिट् भवति, अन्यत्र इट् सहितं रूपं भवति इति। तेन एतदेक विशिष्टं कार्यम् अस्माभिः ज्ञातव्यं। दृशता, तर्हि अत्र इट् निषेधः दृशिशसि वैयात्येति दृश्यता इति अभवत्। शकारात् परे तकारे ष्टुनाष्टुः इति ष्टुत्वे दृश तकारस्य स्थाने टकारे दृष्ट इति भवति। सुप्रत्यये रुत्वे विसर्गे दृष्टः इति सिद्धरूपं भवति, इति रूपसिद्धिः भवति। तदनन्तरं पुनः अग्रे गच्छामः। अग्रिमं रूपमस्ति, तत्र दृष्टः अभवत्। तदनन्तरं पुनः किं भवति, अग्रिमं शसुहिंसायाम् इति धातु, शसुहिंसायाम् इति धातुः अस्ति। भवन्तः क्षम्यताम्, शसु इति धातु, शसुहिंसायाम् इति धातुः अस्ति। पश्य, भुवादिगणे अस्ति। शंसति, शसति, शसतः, शसन्ति, शससि, शसथः, शसथ इति सिद्धरूपं भवति। शसामि, शसावः, शसामः इति सिद्धरूपं। शसधातु, शसति, शसदः इति। एतस्य धातोः उदित् अस्ति धातु। शसधातु, शसधातोः त इति भवति। तत्र शसधातोः पूर्वम् एक उपसर्गः अपि अस्ति, द्विशस् इति अस्ति। उपसर्गपूर्वक शसधातु अविनये अर्थे दृशिशसि वैयात्ये इति सूत्रेण तत्र इट् निषेधः भवति चेत् विशस्त इति रूपं भवति।
तस्मात् सुप्रत्ययरुत्ते विसर्गे विशस्तः इति उदाहरणं भवति। तत्र इदानीम् एक अन्यत्र तु धर्षितः विशसितः इति रूपं भवति। अत्र किमस्ति, किञ्चित् लघु लघु द्वित्रिवाक्यानि सन्ति। भावादिकर्मणोस्तु वैयात्ये दृशिः नास्ति, अत एव नियमार्थमिदं सूत्रमिति वृत्तिः। दृशेः आदित्वे फलं चिन्त्यम् इति हरदत्तः। पश्यतु, तत्र भावादिकर्मणोः तु वैयात्ये दृशिः नास्ति, अत एव नियमार्थमिदं सूत्रमिति वृत्तिः। दृशेः आदित्वे फलं चिन्त्यमिति हरदत्तः। माधवस्तु भावादिकर्मणोरवैयात्ये विकल्पमाह, दृष्टं दर्शितं प्रदृष्टः प्रदर्शितः इति किञ्चित् विवरणम् अस्ति। तत्र विवरणमपि किञ्चित् ईषन्मात्रं विवरणं करिष्यामि। पूर्वमेव अहम् उक्तवान्, दृशधातु आदित् अस्ति। आदित् अस्ति इति किञ्चित् सावधानेन शृणोतु। दृशधातु आदित् अस्ति, तेन कारणेन विभाषा भावादिकर्मणोः इति सूत्रेण भावार्थे कर्मार्थे इट् विकल्पः भवति। एतद् वयं जानीमः, पूर्वं पठितवन्तः। तर्हि तस्मिन् इट् विकल्पेन भवति। तस्य दृशिशसि वैयात्ये इति सूत्रेण नियमार्थं पुनः अत्र अस्मिन् अर्थे इट् नास्ति इति, अर्थात् विकल्पेन इट् प्राप्तं, तस्य पुनः नियमः क्रियते। दृशिशसि वैयात्ये इट् न भवति इति तत्र नियमः क्रियते। तत्र एवम् एकः अर्थः। परन्तु एतस्य नियमार्थत्वं त्यक्त्वा विध्यर्थत्वं किमर्थं न स्वीकर्तुं शक्यते इति एकः प्रश्नः। अर्थात् नियमार्थत्वं न, यदा एवमस्ति, नियमार्थम् अस्ति, परन्तु तत्र अन्ये अर्थे नियमार्थं न स्वीकृत्य विध्यर्थं भवतु इति एकः प्रश्नः। तर्हि भावार्थे कर्मार्थे च, भावार्थे कर्म भिन्नार्थे च, भिन्नार्थे भिन्न वैयात्ये इत्यर्थे तत्र किं भवति, तत्र आदितस्य इति सूत्रेण इट् निषेधः तु तत्र पूर्वं प्राप्तः अपि अस्ति। तत्र उभयतापि भवति। एकत्र ऋषिशसि वैयात्ये इति सूत्रेण तत्र इट् निषेधः, आदितस्य इति सूत्रेणापि इट् निषेधः, उभयता भवति। तर्हि तस्य विषये काशिकाकारस्य कथनमस्ति, भावादिकर्मणोस्तु वैयात्ये दृशिः नास्ति इति। तत्र किमस्ति, अत एव नियमार्थम् इदं सूत्रमिति। अर्थात् काशिकाकारस्य अनुसारं भावार्थे कर्मार्थे वैयात् भावे कर्मणि च वैयात्ये अर्थे दृशधातोः प्रयोगः संभवः एव नास्ति। अतः एतेन सूत्रेण नियमार्थमेव भवति। तर्हि तदा वृत्तिः इति काशिकावृत्तिमध्ये भवति। भावादिकर्मणोः तु वैयात्ये दृशि इति प्रयोगः एव न भवति तत्र इति। दृशिः नास्ति, दृशधातोः प्रयोगः एव तत्र भावार्थे वा कर्मार्थे नास्ति। कर्मणि च भावे कर्मणि च वैयात्ये अर्थे, भावे कर्मणि च वैयात्ये अर्थे दृशधातोः प्रयोगः एव न भवति। तस्माद् नियमार्थमिदं सूत्रम् इति वृत्तिः। नियमार्थमेव सूत्रं भवति। नियमार्थम् इत्युक्ते आदितश्च इति सूत्रेण इट् निषेधः भवति। आदितश्च इति सूत्रेण इट् निषेधः भवति, परन्तु कुत्र भवति सः इट् निषेधः? केवलं वैयात्ये अर्थे इट् निषेधः भवति, अन्यत्र न भवति। आदितश्च इति सूत्रेण इट् निषेधः भवति, सः कस्मिन् अर्थे भवति? केवलं वैयात्ये अर्थे एव इट् निषेधः भवति इति एकः विषयः। अपरन्तु हरदत्तस्य मतं किञ्चित् भिन्नमस्ति। हरदत्तः कथयति दृशेः आदित्वे फलं चिन्त्यम् इति। दृशेः आदित्वे तस्य फलं किमस्ति इति वस्तुतः चिन्तनीयमिति किञ्चित् दीर्घं विवरणमस्ति, अहं त्यजामि एतत्। माधवस्तु भावादिकर्मणोः अवैयात्ये विकल्पमाह। माधवीय धातुवृत्ति, तत्र भावादिकर्मणोः किम् उक्तम्? अवैयात्ये, वैयात्ये अर्थः नास्ति चेत्
दृष्टं दर्शितं प्रदृष्टः प्रदर्शितः इति विकल्पमपि उक्तवान् इति। एतावदेव अहम् अत्र विवरणं करिष्यामि। अहं जानामि एतस्य पूर्णस्पष्टता तु न जाता स्यात्। इदानीं वयं त्यजामः, यदा कालान्तरे एतस्य अवगमनं भवति। किञ्चित् अग्रे वयं पठामः तर्हि अवगन्तुं शक्यते। मूलतः एवमस्ति, द्वयोः मतं भिन्नं, माधवीयवृत्तौ भिन्नमस्ति। तत्र वैयात्ये विकल्पेन रूपं भवति भावादिकर्म भावार्थे कर्मार्थे च इति। हरदत्तस्य मतं तत्र किमस्ति, तेषां पूर्वं यदा हरदत्तस्य मतमस्ति दृशेः आदित्ये फलं चिन्त्यम् इति अस्ति। कौमुदीकारस्य मतं किमस्ति, भावार्थे कर्मार्थे च वैयात्यप्रयोगः नास्ति दृशिधातोः इति तस्य मतमस्ति। एवं मतत्रयम् अत्र अस्ति। भावे कर्मणि च वैयात्ये दृशिः नास्ति इति एकं मतं। तेन कारणेन नियमार्थमिदं सूत्रम्। दृश्यधातोः आदित्ये फलं चिन्त्यम् इति हरदत्तः। माधवमतानुसारं भावे कर्मणि च वैयात्य भिन्ने अर्थे विकल्पः इति। दृष्टं दर्शितं प्रदृष्टः प्रदर्शितः, तत्र तु भावार्थे कर्मार्थे प्रयोगः अस्ति इति तृतीयस्य मतम्। एवम् अत्र मतत्रयम् अस्मिन् विषये अस्ति इति उक्त्वा अद्यतनवयवर्गम् अत्र तिष्ठामः। श्वः दृढः स्थूलबलयोः इति सूत्रेण सह वयं श्वः अस्माकं वर्गस्य आरम्भं कुर्मः। अद्य 77तमः वर्गः समाप्तः। शान्तिमन्त्रेण अत्र अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि मा कश्चित् दुःखभाग् भवेत्। शान्ति शान्ति शान्तिः। धन्यवादः। मिलामः। धन्यवादः। पुनर्मिलामः। पुनर्मिलामः। धन्यवाद महोदय।